श्री गुरुचरणकमलेभ्यो नमः। मातापितृभ्यां नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। श्री सीतारामचन्द्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायण महात्म्यम् अथ प्रथमोऽध्यायः। श्रीरामः शरणं समस्तजगतां रामं विना का गति। रामेण प्रतिहन्यते कलिमलं रामाय कार्यं नमः। रामात्रश्यति कालभीमभुजगो रामस्य सर्वं वशे। रामे भक्तिरखण्डिता भवतु मे रामः त्वमेवाश्रयः। चित्रकूटालयं राममिन्दिरानन्दमन्दिरं वन्दे च परमानन्दं भक्तानामभयप्रदं। ब्रह्मविष्णुमहेशाद्या यस्यांशालोकसाधकाः नमामि देवं चिद्रूपं विशुद्धं परमं भजे। ऋषय ऊचुः भगवन् सर्वमाख्यातं यतः पृष्टं विदुषा त्वया। संसारपाशबद्धानां दुःखानीषु बहूनि च। एतत् संसारपाशच्छेदकः कथमः स्मृतः। खलो वेदोक्तमार्गश्च नश्यन्तीति त्वयोदिताः। अधर्मनितरतानां च यातनाश्च प्रकीर्तिताः। घोरे कलियुगे प्राप्ते वेदमार्गबहिष्कृते पाखण्डत्वं प्रसिद्धं वै सर्वैश्च प्रकीर्तितम्। कामार्ता ह्रस्वदेहाश्च लुब्धा अन्योन्यततत्पराः। खलो सर्वे भविष्यन्ति स्वल्पायुर्बहुपुत्रकाः। स्त्रियः स्वपोषणपरा वेश्याचरणतत्पराः। प्रतिवाक्यमनादृत्य सदान्यो गृहतत्पराः। दुःशीलेषु करिष्यन्ति पुरुषेषु सदा स्पृहाम्। असद्वार्ता भविष्यन्ति पुरुषेषु कुलाङ्गनाः। पुरुषानृतभाषिण्यो देहसंस्कारविवर्जिता। वाचालश्च भविष्यन्ति कलौ प्रायेण योषितः। भिक्षवश्चापि मित्रादि स्नेहसम्बन्धयन्त्रिताः। अन्नोपाधिनिमित्तेन शिष्यान् वदनन्ति लोलुपाः। उभाभ्यामपि पाणिभ्यां शिरः कण्डूयनं स्त्रियः कुर्वन्त्यो गृहभर्तॄणाम् आज्ञां भीत्यन्ततन्द्रिताः। पाखण्डजनसङ्गिनः यदा द्विजा भविष्यन्ति तदा वृद्धिं गतः कलिः। घोरे कलियुगे ब्रह्मन् जनानां पापकर्मिणां। मनः शुद्धिविहीनानां निष्कृतिश्च कथं भवेत्। यथा तुष्यति देवेशो देवदेवो जगद्गुरुः ततो वदस्व सर्वज्ञो सूतधर्मभृताम्बरा। वदसूतमुनिश्रेष्ठ सर्वमेतदशेषतः। कस्य नो जायते तुष्टिः सूत त्वद्वचनामृतात्। सूत उवाच शृणुध्वं ऋषयः सर्वे यदिष्टं वो वदाम्यहं। गीतं सनत्कुमाराय नारदेन महात्मना। रामायणं महाकाव्यं सर्ववेदेषु सम्मतं। सर्वपापप्रशमनं दुष्टग्रहनिवारणं। दुःस्वप्ननाशनं धन्यं भुक्तिमुक्तिफलप्रदं। रामचन्द्रकथोपेतं सर्वकल्याणसिद्धिदं। धर्मार्थकाममोक्षाणां हेतुभूतं महाफलम्। अपूर्वं पुण्यफलदं
शृणुध्वं सुसमाहिताः महापातकयुक्तो वा सर्वपातकैः श्रुत्वैतदार्शं दिव्यं हि काव्यं शुद्धिमवाप्नुयात् रामायणेन वर्तन्ते सुतरां ये जगद्धिताः त एव कृतकृत्याश्च सर्वशास्त्रार्थकोविदा धर्मार्थकाममोक्षाणां साधनं च द्विजोत्तमाः श्रोतव्यं च सदा भक्त्या रामायणपरामृतं पुरार्जितानि पापानि नाशमायान्ति यस्य वै रामायणे महाप्रीतिस्तस्य वै भवति ध्रुवं रामायणे वर्तमाने पापपाशेन यन्त्रितः अनादृत्यो असद्गाथा सद्बुद्धि प्रवर्तते रामायणं नाम परं तु काव्यं सुपुण्यदं वै शृणुतो द्विजेन्द्राः यस्मिन् श्रुते जन्मजरादिनाशो भवत्यदोषः स नरोच्युतः स्यात् वरवरेण्यं वरदं तु काव्यं सन्तारयत्स्यासु च सर्वलोकं सङ्कल्पितार्था प्रमदादिकाव्यं श्रुत्वा च रामस्य पदं प्रयाति ब्रह्मेश विष्णवाख्या शरीरभेदै विश्वं सृजत्यति च पादयश्च तमादिदेवं परमं वरेण्यो माधाय चेत्स्युपयाति मुक्तिं यो नाम जात्याद्यविकल्पहीनः परावराणां परमः परः स्यात् वेदान्तवेद्यः सर्वचाप्रकाशः प्रवीक्षते सर्वपुराणवेदैः ऊर्जे माघे शीते पक्षे चैत्रे च द्विजसत्तमाः नवान्ना खलु श्रोतव्यं रामायणकथामृतम् इत्येवं शृणुयाद्यस्तु श्रीरामचरितं शुभं सर्वान् कामवाप्नोति परत्रामुत्रचोत्तमम् त्रिसप्तकुलसंयुक्तः सर्वपापविवर्जितः प्रियाति रामभवनं यत्र गत्वा न शोचते चैत्रे माघे कार्तिके च शीते पक्षे च वाचयेत् नवाश्रु महापुण्यं श्रोतव्यं च प्रयत्नतः रामायणमादिकाव्यं स्वर्गमोक्षप्रदायकं तस्मादघोरे कलियुगे सर्वधर्मबहिष्कृते नवभिर्दिने श्रोतव्यं रामायणकथामृतं रामनामपरायेतु घोरे कलियुगे द्विजा तथैव कृतकृत्याश्च न कलिर्बाधते हितान् कथा रामायणस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि दुष्टानां पापनाशनं तावत् पापानि देहेऽस्मिन् निवसन्ति तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्रामायणं नरहि दुर्लभैव कथालोके श्रीमद्रामायणोद्भवा कोटिजन्मसमुत्थेन पुण्येनैव तु लभ्यते ऊर्जे माघे शीते पक्षे चैत्रे च द्विजसत्तमाः यस्य श्रवणमात्रेण शोदाशोऽपि विमोचितः गौतमशापतः प्राप्तः शौदाशो राक्षसीं तनूं रामायणप्रभावेण विमुक्तिं प्राप्तवान् पुनः यस्त्वेतत् शृणुयाद्भक्त्या रामभक्तिपरायणः समुच्यते महापापै पुरुषः पापकात्।